वर्स 4 एते सर्वे समागम्य विमानैः सूर्यसन्निभैः आगम्य नागरीं लंकां अभिजग्मुश्च राघवम्। एते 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 सर्वे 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 समागम्य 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 एते सर्वे समागम्य एते सर्वे समागम्य एते सर्वे समागम्य विमानैः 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 सूर्य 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 सन्निभैः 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 विमानैः सूर्य सन्निभैः विमानैः सूर्य सन्निभैः विमानैः सूर्य सन्निभैः एते सर्वे समागम्य विमानैः सूर्य सन्निभैः एते सर्वे समागम्य विमानैः सूर्य सन्निभैः एते सर्वे समागम्य विमानैः सूर्य सन्निभैः आगम्य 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 नगरीं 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 लंकां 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 आगम्य नगरीं लंकां आगम्य नगरीं लंकां आगम्य नगरीं लंकां अभिजग्मुश्च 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 राघवम् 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 अभिजग्मुश्च राघवम् अभिजग्मुश्च राघवम् अभिजग्मुश्च राघवम् आगम्य नगरीं लंकाम् अभिजग्मुश्च राघवम् आगम्य नगरीं लंकाम् अभिजग्मुश्च राघवम् आगम्य नगरीं लंकाम् अभिजग्मुश्च राघवम् एते सर्वे समागम्य विमानैः सूर्यसन्निभैः आगम्य नगरीं लंकाम् अभिजग्मुश्च राघवम् एते सर्वे समागम्य विमानैः सूर्यसन्निभैः आगम्य नगरीं लंकाम् अभिजग्मुश्च राघवम् एते सर्वे समागम्य विमानैः सूर्यसन्निभैः आगम्य नगरीं लंकाम् अभिजग्मुश्च राघवम् एते सर्वे समागम्य विमानैः सूर्यसन्निभैः आगम्य नगरीं लंकाम् अभिजग्मुश्च राघवम् एते सर्वे समागम्य विमानैः सूर्यसन्निभैः आगम्य नगरीं लंकाम् अभिजग्मुश्च राघवम् एते सर्वे समागम्य विमानैः सूर्यसन्निभैः आगम्य नगरीं लंकाम् अभिजग्मुश्च राघवम्।